सारसागरे मग्नं दीनं मां करुणानिधे दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवा मामुद्धरभवार्णवाद् श्रीमद्भागवदाख्योऽयं श्रीमद्भागवदा प्रत्यक्ष कृष्ण एव हि प्रत्यक्ष कृष्ण एव हि स्वीकृतोऽसि मयानाथ स्वीकृतोऽसि मया नाथ मुक्त्यर्थम् भवसागरे मुक्त्यर्थम् भवसागरे मनोरथो मदीयोऽयम् मनोरथो फलः सर्वधा त्वया फलः सर्वधात्वया दुर्विघ्नेनैव कर्तव्य दुर्विघ्नेनैव कर्तव्या दासोहं तव केशव दासोऽहं तव केशव शुकरूपप्रबोधन्या शुकरूप सर्वशास्त्रविशारद सर्वशास्त्रविशारद सर्वशास्त्रविशारदा कथा प्रकाशेन एतत् कथा प्रकाशेन मदज्ञानं विनाशय मदज्ञानं विनाशय वेदव्यसितनाथाय वेदव्यसितनाथाय पराशरसुताय च पराशरसुताय च सुखाय आनन्दरूपाय सुखाय आनन्दरूपाय तस्मै व्यासायते नमः तस्मै व्यासायते नमः वासुदेवाय कृष्णाय वासुदेवाय देवकीनन्दनाय च देवकीनन्दनाय च नन्दगोपकुमाराय नन्दगोपकुमाराय गोविन्दाय ഗോവിന്ദായ നമോ നമ കൃഷ്ണായ കൃഷ്ണായ വാസുദേവായ കൃഷാ വാസുദേവാ കൃഷ്ണ വാസുദേവാ പരമാത്മന പരമാത്മന പ്രണതക്ലേശനശ ഗോവിന്ദായ നമോ നമ ഗോവിന്ദായ नन्दनं वसुदेवस्य नन्दनं वसुदेवस्य नन्दगोपस्य नन्दनं नन्दगोपस्य नन्दनम् यशोदानन्दनं वन्दे यशोदानन्दनं वन्दे देवकी नन्दनं सदा नन्दनं सदा वक्रतुण्डमहाकाय वक्रतुम् नमः कोटिसूर्यसमप्रभा कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देवा निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा सर्वकार्येषु सर्वदा सदा शिवसमारम्भा सदा शिवसमारम्भा शङ्कराचार्यम மாரியேருபரம் பந்த குபரம் பரவ शिवकरं शान्तं शिवं शिवकरं शान्त शिवात्मानं शिवोत्तमं शिवात्मारं शिवोक्तम शिवमार्गप्रणेतारं शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवं प्रणतोऽस्मि सदा शिवं सर्वमङ्गलमङ्गल्ये सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाध णि नमोऽस्तु दे भूतनाथ सदानन्द भूतनाथ सदानन्द सर्वभूतदया परा सर्वभूतदया परा रक्ष महाबाहोक्ष रक्ष महाबाहो शास्त्रे तुभ्यं नमो नमः शास्त्रे तुभ्यम् नमो नमः विद्याय कार्तिकेयाय स्कन्दाय कार्तिकेया पार्वतीनन्दनाय च पार्वतीनन्दनाय च महादेवकुमाराय महादेवकुमाराय सुब्रह्मण्यायते नमः ते नमो भगवते तुभ्यम् नमो भगवते तुभ्यम् पुरुषाय महात्मने पुरुषाय महात्मने ने हरये अद्भुतसिंहाय हरये अद्भुतसिंहाय ब्रह्मणे परमात्मने ब्रह्मणे परमात्मने नमः सूर्याय सोमाय नमः सूर्याय सोमाय मङ्गलाय बुधाय च मङ्गाय बुधाय च गुरुशुक्रशनिभ्यश्च गुरुशुक्रशनिभ्यश्च राधवे केतवे नमः राहवे केतवे अन्यथा शरणं नास्ति अन्यथा शरणं नास्ति त्वमेव शरणं मम त्वमेव शरणं मम तस्मात् कारुण्यभा